भगवते वासुदेवाय। मैत्रेय उवाच विजिताश्वोऽधिराजासीत् पृथुपुत्रः पृथुश्रवाः। यवीयोऽभ्यो ददात् काष्ठा भ्रातृभ्यो भ्रातृवत्सलः। हर्यक्षायादिशत् प्राचीन् धूम्रकेशाय दक्षिणाम्। प्रतीचीं वृकसंज्ञाय तुर्यान्द्रविणसे विभुः। अन्तर्धानगतिं शक्राल्लब्ध्वान्तर्धानसंज्ञितः। अपत्यत्रयमाधत्त शिखण्डिन्यां सुसम्मतम्। पावकः पवमानश्च शुचिरित्यग्नयः पुरा। वसिष्ठशापादुत्पन्नाः पुनर्योगगतिं गताः। अन्तर्धानो नभस्वत्यां हविर्धानमविन्दत। य इन्द्रमश्वहर्तारं विद्वानपि न जघ्निवान्। राज्ञां वृत्तिं करादानदण्डशुल्कादिदारुणाम्। मन्यमानो दीर्घसत्रव्याजेन विससर्जः। तत्रापि हंसं पुरुषं परमात्मानमात्मदृक्। यजंस्तल्लोकतामापकुशलेन समाधिना। हविर्धानाद्धविर्धाने विदुरासूतषट्सुतान्। बर्हिषदङ्गजं शुक्लं कृष्णं सत्यञ्जितव्रतम्। बर्हिषत्सु महाभागो हविर्धानिः प्रजापतिः। क्रियाकाण्डेषु निष्णातो योगेषु च कुरुद्वः। यस्येदं देवयजनमनुयज्ञं वितन्वतः। प्राचीनाग्रैः कुशैरासीदास्त्रितं वसुधातलम्। सामुद्रीं देवदेवोक्तामुपजेमे शतद्रुतिम्। यां वीक्ष्य चारु सर्वाङ्गीं किशोरीं सुष्ठ्वलङ्कृताम्। परिक्रमन्तीमुद्वाहे चकमेऽग्निशुकीमिव। विबुधासुरगन्धर्वमुनिसिद्धनरोरगाः। विजिताः सूर्यया दिक्षु वर्णयन्त्यैव नूपुरैः। प्राचीनबर्हिषः पुत्राः शतद्रुत्यान् दशाभवन्। तुल्यनामव्रताः सर्वे धर्मस्नाताः प्रचेतसः। पित्रादिष्टाः प्रजासर्गे तपसेर्नवमाविशन्। दशवर्षसहस्राणि तपसार्चं तपस्पतिम्। यदुक्तं पथि दृष्टेन गिरिशेन प्रसीदत। तद्ध्यायन्तो जपन्तश्च पूजयन्तश्च संयताः। विदुर उवाच प्रचेतसां गिरित्रेण यथासीत् पथि सङ्गमः। यदुताह हरः प्रीतस्तन्नो ब्रह्मन्वदार्थवत्। सङ्गमः खलु विप्रर्षे शिवेनेह शरीरिणाम्। दुर्लभो मुनयो दध्युरसङ्गाद्यमभीप्सितम्। आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे। शक्त्या युक्तो विचरति घोरया भगवान् भवः। मैत्रेय उवाच प्रचेतसः पितुर्वाक्यं शिरसादाय साधवः। दिशं प्रतीचीं प्रययुस्तपस्यादृतचेतसः। समुद्रमुपविस्तीर्णमपश्यन् सुमहत्सरः। महन्वन इव स्वच्छं प्रसन्नसलिलाशयम्। नीलरक्तोत्पलाम्भोजकल्हारेन्दीवराकरम्। हंससारसचक्राह्वकारण्डवनिकूजितम्। मत्तभ्रमरसौस्वर्यहृष्टरोमलताङ्घ्रिपम्। पद्मकोशरजो दिक्षु विक्षिपत्पवनोत्सवम्। तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरम्। विसिस्म्यो राजपुत्रास्ते मृदङ्गपणवाद्यनो। तर्ह्येव सरसस्तस्मान्निष्क्रामन्तं सहानुगम्। उपगीयमानममरप्रवरं विबुधानुगैः। तप्तहेमनिकायाभं शितिकण्ठं त्रिलोचनम्। प्रसादसुमुखं वीक्ष्य प्रणेमुर्जातकौतुकाः। सतान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः।
धर्मज्ञान् शीलसम्पन्नान् प्रीतः प्रीतानुवाचः। श्रीरुद्र उवाच यूयं वेदिषदः पुत्रा विदितं वश्चिकीर्षितम् अनुग्रहाय भद्रं व एवं मे दर्शनं कृतम्। यः परं ब्रह्मसः साक्षात् त्रिगुणाज्जीवसंज्ञितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे। स्वधर्मनिष्ठः शतजन्मभिः पुमान् विरिञ्चतामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवं पदं यथाहं विबुधाः कलात्यये। अथ भागवता यूयं प्रियास्थ भगवान् यथा न मद्भागवतानाञ्च प्रेयानन्योऽस्ति कर्हिचित्। इदं विविक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयसकरं चापि श्रूयतां तद्वदामि वः। मैत्रेय उवाच इत्यनुक्रोशहृदयो भगवानाहताञ्छिवः बद्धाञ्जलीन् राजपुत्रान् नारायणपरो वचः। श्रीरुद्र उवाच जितन्त आत्मविद्धुर्यस्वस्तये स्वस्तिरस्तु मे भवता राधसाराद्धं सर्वस्मात्मने नमः। नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे सङ्कर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने। नमो नमो निरुद्धाय हृषीकेशेन्द्रियात्मने। नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिषदे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे। नम ऊर्जैषेत्रय्याः पतये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीजसे नमस्त्रैलोक्यपालाय सहवोजोबलाय च अर्थलिङ्गाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय मृत्यवे दुःखदाय च नमस्ताशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय साङ्ख्ययोगेश्वराय च शक्तित्रयसमेताय मीढुषे हङ्कृतात्मने चेत आकूतिरूपाय नमो वाचो विभूतये दर्शनन्नो दिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्रावृद्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रुसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसितापाङ्गमलकैरुपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलं शङ्खचक्रगदापद्ममालामण्युत्तमर्धिमत् सिंहस्कन्धत्विषो बिभ्रत्सौभगग्रीवकौस्तुभं श्रियानपायिन्याक्षिप्तनिकषाश्मोरसोल्लसत् पूररेचकसंविघ्नबलिवल्गुदलोदरं प्रतिसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया श्यामश्रोण्यधिरोचिष्णुर्दुकूलस्वर्णमेखलं समचार्वङ्घ्रिजङ्घोरुनिम्नजानुसुदर्शनं
पदाशरत्पद्मपलाशरोचिषा नखद्युभिर्नोऽन्तरघं विधुन्वता प्रदर्शय स्वीयमपास्तसाध्वसम्पदं गुरो मार्गगुरुस्तमोजुषा एतद्रूपमनुध्येयमात्मशुद्धिमभीप्सतां यद्भक्तियोगो भयदस्वधर्ममनुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वाराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तन्दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत्पादमूलं विना बहिः यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्यशौर्यविस्फूर्जितभ्रुवा क्षणार्धेनापि तुलयेन स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः अथानघाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिस्नानविधूतपाप्मनां भूतेष्वनुक्रोशसुसत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एष नस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायाञ्च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिम् यत्रेदं व्यज्यते विश्वं विश्वस्मिन्नवभाति यत् तत्त्वं ब्रह्मपरं ज्योतिराकाशमिव विस्तृतम् यो माययेदं पुरुरूपया सृजद्बिभर्ति भूयः क्षपयत्यविक्रियः यद्भेदबुद्धिः सदिवात्मदुःस्थया तमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधुयजन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च तयेव कोविदाः त्वमेक आद्यः पुरुषः सुप्तशक्तिस्तया रजः सत्त्वतमो विभिद्यते महानहं खं मरुदग्निवार्धराः सुरर्षयो भूतगणा इदं यतः सृष्टं स्वशक्त्येदमनुप्रविष्टश्चतुर्विधं पुरमात्मांशकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते हृषेकैर्मधुसारघं यः स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः भूतानि भूतैरनुमेय तत्त्वो घनावलीर्वायुरिवाविषह्यः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो हिरिवाखुमन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेव मानव्यजमानकेतनः विशङ्कयास्मद्गुरुरर्चति स्म यद्विनोपपत्तिं मनवश्चतुर्दश अथ त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयध्वस्तमकुतश्चिद्भयागतिः इदं जपत भद्रं वो विशुद्धा नृपनन्दनाः स्वधर्ममनुतिष्ठन्तो भगवत्यर्पिताशयाः तमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृणन्तश्च ध्यायन्तश्च सकृद्धरिं योगादेशमुपासाद्य धारयन्तो मुनिव्रताः समाहितधियः सर्व एतदभ्यसदादृताः इदमाह पुरास्माकं भगवान् विश्वसृक्पतिः भृग्वादीनामात्मजानां सिसृक्षुः संसिसृक्षतां ते वयं नोदिताः सर्वे प्रजासर्गे प्रजेश्वराः अनेन ध्वस्ततमसः सिसृक्ष्मो विविधाः प्रजाः अथेदं नित्यदा युक्तो जपन्नवहितः पुमान् अचिराच्छ्रेय आप्नोति वासुदेवपरायणः श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखन्तरति दुष्पारं ज्ञाननौर्व्यसनार्णवम् य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवं
अधीयानो दुराराध्यं हरिमाराधयत्यसौ विन्दते पुरुषोमुष्माद्यद्यदिच्छत्य सत्वरम् मद्गीतगीतात् सुप्रीतात् श्रेयसामेकवल्लभात् इदं यः कल्यवुत्थाय प्राञ्जलिश्रद्धयान्वितः शृणुयाच्छ्रावयेन्मर्त्योः मुच्यते कर्मबन्धनैः गीतं मजेदं नरदेवनन्दनाः परस्य पुंसः परमात्मनस्तवं जपन्त एकाग्रधियस्तपो महत् चरध्वमन्ते तत आप्स्यथेप्सितम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रगीतं नाम 24. सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द।